च निवेक्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुक्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्ध्याय च शूर्ध्याय च नमः पर्णाय च पर्णसदाय च नमः उत्कुर्माणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः एगुकट्योधन वो नमो नमः वाहगिरिकेभ्यो देवानागुहृदयेभ्यो नमो विष्णुभक्तेभ्यो नमो वृक्षिणत्केभ्यो नमः आनिरतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानां मेघां पशूनां भीर्मारोन्मोचनः किञ्चन ममत इमा रुद्राय तव शेखवर्धिने क्षयद्वीराय प्रभरामहे मति यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं राते रुद्रशिवासनोः शिवा विश्वाहा भेखजी शिवा रुद्रस्य भेखजी दयानो मृडजीवसे परिणो रुद्रस्य हेते वृणक्तु परित्वे खशदुर्मतिरघायोः अवस्थिरामगवद्भजनुगमी भ्रष्टोकायतनयाय मृडामी दुष्टमशिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृतिं वसा न आचर पिनाकं विव्रदागहे विकीर्द्रविलोहिता नमस्ते अस्तु भगवा जास्ते सहस्रगुंहेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाहुस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृते असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्यां रेखागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवा अधिरेखागुं सहस्रयोजने वधन्वानि नीलग्रीवाः सिद्धिकण्ठादिवगुं रुद्रा उपसृताः रेखागुं सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः सिद्धिकण्ठाः सर्वा क्षमाचराः रेखागुं सहस्रयोजने वधन्वानि तन्मसि जे वृक्षे खुशग्विञ्जरा नीलग्रीवा विलोहिताः रेखागुं सहस्रयोजने वधन्वानि तन्मसि ये भूतानामधिपतयो विशिखा सह कवर्धिनः रेखागुं सहस्रयो